इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। अद्य प्रधानमन्त्री नरेन्द्र मोदी वाराणसी नगरस्य मेहन्दीगंज क्षेत्रे 84,800,300,कोट्यधिकरूप्यकाणां 44 परियोजनानां शिलान्यासं विहितवान्। विदेशमन्त्री डॉ जयशंकरः उक्तवान् यत् अमेरिकादेशेन विश्वेन सह आत्मानं कथं योजनीयमिति दृष्टिकोणं मौलिकरूपेण परिवर्तितमस्ति, अथ च अस्य परिणामाः प्रत्येकस्मिन् क्षेत्रे अनुभूयमानाः सन्ति। दक्षिण कोरिया सीरियेति देशाभ्याम् औपचारिकरूपेण कौटनीतिक सम्बन्धाः पुनः स्थापिताः सन्ति। अमेरिकीय विदेशमन्त्री मार्को रूबियो प्रोक्तवान् यत् ईरानस्य परमाणु कार्यक्रममालक्ष्य परिचर्चायै अमेरिकादेशः श्वः ईरानदेशेन साकं वार्तां करिष्यति। अपि च आईपीएल इत्याख्यायां क्रिकेट क्रीडा मालिकायाम् अद्य चेन्नई नगरस्य एमए चिदम्बर क्रीडाङ्गणे चेन्नई सुपर किंग्स इति दलस्य सामुख्यं सन्ध्यायां 7:30 कोलकाता नाइट राइडर्स इति दलेन सह भविष्यति। अथ वार्ताः विस्तरेण। अद्य प्रधानमन्त्री नरेन्द्र मोदी वाराणसी नगरस्य मेहन्दीगंज क्षेत्रे 84,800,300,कोट्यधिकरूप्यकाणां 44 परियोजनानां शिलान्यासं विहितवान्। एतासु परियोजनासु मार्ग संरचना, विद्युत्, शिक्षा, पर्यटन चेति क्षेत्राणां विकासः सम्मिलितो वर्तते, यस्य उद्देश्यं प्रदेशस्य समग्र प्रगतेः प्रवर्तनं संवर्धनं च वर्तते। जनसभां सम्बोधयता प्रधानमन्त्रिणा उक्तं यत् अधुना काशीति नगरी न केवलं प्राचीनतायाः प्रतीकभूतास्ति, अपितु विकासस्य आदर्शभूताप्यस्ति। सः नगरस्य द्रुतविकासस्य प्रशंसां कुर्वन् प्रोक्तवान् यत् नागरिकसुविधासु उन्नतविकासेन सह धार्मिक पर्यटनोन्नयनेन चैतत् प्राचीननगरम् आधुनिकनगरीयकेन्द्रत्वेन परिवर्तितम् अस्ति। कनेक्टिविटी को मजबूती देने वाले अनेक इंफ्रास्ट्रक्चर प्रोजेक्ट्स, घर घर तक नल से जल पहुंचाने का अभियान, शिक्षा, स्वास्थ्य और खेल सुविधाओं का विस्तार, हर परिवार, हर युवा को बेहतर सुविधाएं देने का संकल्प, ये सारी योजनाएं पूर्वांचल को विकसित पूर्वांचल बनाने की दिशा में मील का पत्थर बनने वाली है। प्रधानमन्त्री नरेन्द्र मोदी अद्य मध्यप्रदेशस्य अशोकनगर जनपदे सम्प्राप्तः। सः गुरुजी महाराज मन्दिरे प्रार्थनां विहितवान्। तत्र सः ईशागढ़ क्षेत्रे श्री आनंद धाम मन्दिर संकुलस्य अपि दर्शनम् अकरोत्। मध्यप्रदेशस्य मुख्यमन्त्री डॉक्टर मोहन यादवः प्रोक्तवान् यत् राज्यस्य जनाः प्रधानमन्त्रिणः स्वागतं कर्तुम् उत्सुकाः सन्ति। प्रधानमंत्री श्रीमान नरेंद्र मोदी जी मध्य प्रदेश की धरती पर पधार रहे हैं। हम सब सौभाग्यशाली हैं। अशोकनगर में पवित्र आनंद धाम पर आज वो अपना न केवल दर्शन पूजन का उनका कार्यक्रम है, बल्कि मध्य प्रदेश के लिए भी उनका असीम प्रेम है। उनके नेतृत्व में विरासत से विकास के सभी संकल्पों को लेकर के मध्य प्रदेश सरकार कदम से कदम मिला के चलेगी। मैं उम्मीद करता हूं कि उनका दौरा हमारे लिए एक बार गरिमा, गौरव और आनंद संपन्न होगा। विदेशमन्त्री डॉ जयशंकरः उक्तवान् यत् अमेरिकादेशेन विश्वेन सह आत्मानं कथं योजनीयमिति दृष्टिकोणं मौलिकरूपेण परिवर्तितम् अस्ति, अथ च अस्य परिणामाः प्रत्येकस्मिन् क्षेत्रे अनुभूयमानाः सन्ति। डॉ जयशंकरः नवदिल्ल्यां समायोज्यमाने ग्लोबल टेक सम्मिटाख्ये वैश्विकाभियान्त्रिके सम्मेलने अद्य प्रातः भाषमाणः आसीत्। Tech has made trade much more national security sensitive. We had almost an autonomous discussion about reliable and resilient supply chains, and one about trusted and transparent digital existence. The two have really fused together, and that fusion will become deeper, and it will make the traditional model of partnerships much more difficult to take forward. दक्षिण कोरिया सीरियेति देशाभ्याम् औपचारिकरूपेण कौटनीतिक सम्बन्धाः स्थापिताः सन्ति। यद्धि सीरिया देशस्य राष्ट्रपतेः अहमद अल शरा इत्येतस्य संक्रमणकालीनाय प्रशासनाय महत्वपूर्णमस्तीति विशेषज्ञानां मतिः। ह्यः दमिश्क इत्यत्र दक्षिण कोरिया देशस्य विदेशमन्त्री चो ताए युल सीरिया देशस्य च विदेशमन्त्री असद अल शैबानी इत्येतयोर्मध्ये कौटनीतिक सम्बन्धाः औपचारिकरूपेण पुनः स्थापिताः।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः इत्यस्याः स्लोवाकिया देशस्य यात्रा सफलतया सञ्जातास्ति। तस्याः एषा यात्रा अनेककारणात् ऐतिहासिकी आसीत्। प्रायः 30 वर्षाणाम् अन्तरालस्य अनन्तरं यात्रैषा अभवत्। राष्ट्रपतिः द्रौपदी मुर्मुः स्लोवाकिया देशस्य राष्ट्रपतिना पीटर पेलेग्रीनी वर्येण, प्रधानमन्त्रिणा रॉबर्ट फिको वर्येण च साकं मिलितवती। सममेव प्रतिनिधिमण्डलस्तरीया वार्ता च अभवत्। अस्मिन् यात्रावधौ 2 सन्धिपत्रे अपि हस्ताक्षरिते। राष्ट्रपतिः नित्रा नगरस्य टाटा जगुआर लैंड रोवर निर्माण संयन्त्रस्यापि यात्रां विहितवती। नित्रा नगरस्थ कॉन्स्टेंटाइन द फिलोसोफर विश्वविद्यालयेन राष्ट्रपति द्रौपदी मुर्मु मानद डॉक्टरेट इति उपाधिना विभूषिता। राष्ट्रपतिः स्लोवाकिया भारत वैश्विक मंचम् अपि संबोधितवती। स्लोवाकिया देशस्य राष्ट्रपतिः संयुक्त राष्ट्र सुरक्षा परिषद स्थायी सदस्यतायै स्लोवाकिया देशस्य समर्थनं पुनः प्रतिपादितवान्। अपरतः राष्ट्रपतिः मुर्मुः स्लोवाकियायाः एतत् पदक्षेपस्य प्रशंसाम् अकरोत्। इयं यात्रा वाहनस्य रेलमार्गस्य जैव ईंधनस्य चेत्येषु क्षेत्रेषु द्वयोः देशयोः मध्ये व्यावसायिक सम्बन्धान् अधिकं गतिं प्रददाति। राष्ट्रपतिः द्रौपदी मुर्मुः नवदिल्ली नगरं प्रति प्रस्थानात् पूर्वं ब्रातिस्लावा स्लोवाकिया उभयोः देशयोः भारतीय व्यापार प्रतिनिधिमण्डलस्य सदस्यैः सह संवादसत्रे उपस्थिता आसीत्। अमेरिकीय विदेशमन्त्री मार्को रूबियो प्रोक्तवान् यत् ईरानस्य परमाणु कार्यक्रममालक्ष्य परिचर्चायै अमेरिकादेशः श्वः ईरानदेशेन साकं वार्तां करिष्यति। अमेरिकादेशस्य विशेष प्रतिनिधि स्टीव विटकॉफ, एकः वरिष्ठः ईरानदेशस्य नेता, चोभयोः मध्ये परिचर्चा अस्य सप्ताहस्य अन्ते ओमानदेशे सञ्जायमाना वर्तते। ईरान अमेरिकयोः देशयोः प्रतिनिधिमण्डलसदस्याः श्वः मध्याह्नात् प्राक् ओमानस्य मस्कट राजधान्यां सम्प्राप्स्यन्ते। सममेव ओमानस्य विदेशमन्त्रिणं समम् उपवेशनानन्तरं ते अमेरिकीय सदस्यैः सह वार्तां करिष्यन्ति। वाणिज्योद्योग मन्त्रिणा पीयूष गोयलेन प्रोक्तं यत् भारतदेशः यूरोपीय संघेन सह मुक्त वाणिज्यिक सम्बन्धान् वाञ्छतीति। सः अद्य नवदिल्ल्याम् इटली इंडिया बिजनेस साइंस एंड टेक्नोलॉजी फोरम इत्याख्ये इटली भारतयोः आधुनिक विषय सम्बद्धे सम्मेलने भाषमाणः आसीत्। श्री गोयलः अवोचत् यत् अस्य मञ्चस्य उद्देश्यमस्ति यत् इटली भारतयोः व्यापारिक संगठनैः सह पारस्परिक सहयोगाभिवर्धनम् इति। This forum is a very timely platform and a good opportunity for all of us to collectively resolve to implement the Joint Strategic Action Plan 2025-29 launched by Honorable Prime Minister Narendra Modi and Honorable Prime Minister Giorgia Meloni in November of 2024. जम्मू कश्मीरस्य किश्तवाड़ इति जनपदे सुरक्षाबलानां संयुक्तदलेन एकस्मिन् संघट्टे एकः आततायी मारितः। अस्मद्वार्ताहरेण सूचना दत्ता यत् गुप्तसूचनानुसारं बुधवासरे किश्तवाड़ जनपदस्य चतरुवनेति क्षेत्रे संयुक्तरूपेण अन्वेषणाभियानं सुरक्षाबलैः प्रचालितम्। अवसरेऽस्मिन् आततायिना गोलिकाभिः आक्रमणारब्धः। तदनन्तरं प्रत्युत्तरात्मकायां प्रक्रियायां क्रूरकर्मा एषः व्यापादितः। सम्प्रत्यपि तत्र अन्वेषणाभियानं प्रचाल्यते। अन्याश्च सूचनाः प्रतीक्ष्यन्ते। IPL इत्याख्यायां क्रिकेट क्रीडामालिकायाम् अद्य चेन्नई नगरस्य MA चिदम्बरम क्रीडाङ्गणे चेन्नई सुपर किंग्स इति दलस्य सामुख्यं सन्ध्यायां 7:30 कोलकाता नाइट राइडर्स इति दलेन सह भविष्यति। एतन्मध्ये ऋतुराज गायकवाड़ इत्यस्य स्थाने महेन्द्र सिंह धोनीति प्राक्तनः भारतीय दलनायकः इतः परं चेन्नई सुपर किंग्स इति दलस्य नायकत्वं निर्वहनं करिष्यति। इति वार्ताः।